श्रीरामद्वादशनामस्तोत्रम्। अस्य श्रीरामद्वादशनामस्तोत्रमहामन्त्रस्य निटिलाक्षो भगवान् ऋषिः अनुष्ठुप् छन्दः। श्रीरामचन्द्रो देवता श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। स्तोत्रम्। प्रथमं श्रीधरं विद्या, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं दुर्वादरश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनं, द्वादशैतानि नामानि यः पठेत्तृतीयान्वितः। अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गौहत्यादिनिवारणम्, सप्तवारं पठेन् नित्यं सर्वारिष्टनिवारणं, ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेकशतं पुण्यं ब्रह्मलोके गमिष्यति। इति श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्। जय जय श्रीराम।